प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे चुक्तिपाशामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां नृणुतु मे गृहात् दन्तद्वारां दुरादर्शां तपुष्टां करीषिणीम् ईश्वरें सर्वभूतानां तामिहोपहवे श्रियं मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीसयतामिषः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपः शुद्धानि चिक्लीतवस मे गृहे निजदेवी मातरं श्रियं वासे मे कुले आर्द्रां प्रणीमुष्टिं नाम हेममालिनीं शूज्ञाहृण्मयीं लक्ष्मीं जातवेदो ममावह ताम् आवह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां प्रियं प्रभूतं गावो दासोऽश्वान् विन्देयं पुरुषानहम् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ निरञ्जनाय विद्महे निराभासाय धीमहि तन्नो श्रीनिवासः प्रचोदयात् ॐ प्रकृतिं विद्यां सर्वभूतितप्रदां श्रद्धां भूतिं सुरभिं नमामि परमात्मिकां वाचं पद्मालयां पद्मां शुचिं स्वाहां सुधां धन्यारण्यमयीं लक्ष्मीतपुष्टां विभावरीं अदितिं जदितिं दीप्तां वसुधामसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपदां बुद्धां बुद्धिमहामणिवल्लभाम् अशोकामूर्तां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयं करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभाप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धनीं पुण्यगन्धां सुप्रसन्नां प्रसादायमुखी प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दुरामिन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विस्तुजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिविस्मरणीं शान्तां शुक्लमाल्याम्बरां प्रियं भास्करीं तिरुवनिलयाम्बरारोहामसुष्मिनीं वसुन्धरामुदारां गृहणीं हेममालिनीं धनधानिकरीं सौम्यां सुभद्रां इन्द्रप्रवेशुन्दतां नन्दां वरलक्ष्मीं सुप्रदां स्वाकारां समुपतनयां दयां मंगलां देवी विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रवारिणीं नवदुर्गां महाकालीं ब्रह्म विष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रायतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां प्रेमनमन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां वां त्रैलोककुटुम्बिनीं रसजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षि श्रीविष्णुकमलवासिनि विश्वमातः क्षीरोदये कमलकोमलगर्भगौरी लक्ष्मीपशि सततं नमतां शरण्ये ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि